ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अजन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र एकसप्ततितमः पाठः प्रवृत्तः। तस्मिन् पाठे वयं सर्वादौ तत्र वातप्रमेयशब्दविषये पठितवन्तः। वातप्रमेयशब्दः द्विधा सिद्ध्यति। औणादिकः ई प्रत्ययः यः भवति वातप्रमेयः इति सूत्रेण सः प्रत्ययः निपात्यते। तदन्तः एकः वातप्रमेयशब्दः स च माङ् धातुः तत्र निपात्यते। अपरश्च क्विप् प्रत्ययान्तः तत्र ई प्रत्ययपक्षे प्रथमाविभक्तेः एकवचने वातप्रमेयः इति रूपं भवति। तत्र द्विवचने वातप्रम्यौ वातप्रम्यः, वातप्रम्यः इति तु बहुवचने, द्विवचने वातप्रम्यौ इति रूपं भवति इति अस्माभिः पठितं। सम्बोधने हे वातप्रमेयः इति रूपं दृष्टं। सम्बोधने दीर्घ ईकारान्तानां प्रयोगः न भवति इति तत्र व्याख्यायां कश्चन पक्षः अपि अस्माभिः श्रुतः। तदनन्तरं द्वितीयाविभक्तेः एकवचने अमिपूर्वम् इत्यनेन पूर्वरूपं भवति वातप्रमीम् इति सिद्ध्यति। ततश्च द्विवचने वातप्रम्यम् इति रूपं भवति। ततः बहुवचने वातप्रमीन् इति रूपं भवति। तृतीयाविभक्तेः एकवचने वातप्रम्य, ततः वातप्रमीभ्याम् इति द्विवचने भवति। बहुवचने तु वातप्रमीभ्यः इति रूपं भवति। चतुर्थी विभक्तेः एकवचने वातप्रम्ये, द्विवचने वातप्रमीभ्यां, बहुवचने वातप्रमीभ्यः। वातप्रम्यः इति पुनः षष्ठ्यन्तस्य मूल्यरूपं दत्तं। वातप्रमीभ्याम् इति षष्ठी द्विवचन नैव पञ्चमी द्विवचनस्य रूपं भवति। वातप्रम्यः इति पुनः षष्ठीविभक्तेः एकवचनस्य रूपं दत्तं। पूर्वं वातप्रम्यः यद्दत्तं तद् पञ्चम्यन्तं, द्वितीयं वातप्रम्यः इति यद्दत्तं तत् षष्ठ्यन्तं। वातप्रम्यः इति द्विवचने, पञ्चमी विभक्तेः एकवचने वातप्रम्याम् इति रूपं भवति। दीर्घत्वात् प्रकृतिर्नुट् न भवति, अपि च ङौ अर्थात् ङि प्रत्यये परतः तु सवर्णदीर्घः भवति। वातप्रमी इति रूपं भवति। वातप्रमी इति सप्तम्यन्तं पठितं। पूर्वं हे वातप्रमीः इति तु सम्बोधने पठितं। तत्र मया सप्तमी इति उक्तं चेत् परिष्करणीयं। गतपाठे अस्माभिः विस्तरेण पठितमपि। अपि च ययि पपि इति अनयोः द्वयोः शब्दयोः विषये अपि अस्माभिः तत्र विशेषः पठितः। उभयोः व्युत्पत्तिः अपि पठिता। ततः क्विबन्तपक्षे अपि वातप्रमेयशब्दः यः सिद्ध्यति तत्र तु अमिषसि गौ च विशेषः भवति इत्युक्तम्। अतः अमि तत्र यणेव भवति। वातप्रम्यं, वातप्रम्यः, वातप्रम्यि इति त्रीणि रूपाणि तत्र भवन्ति। ततश्च एरनेकाचो संयोगपूर्वस्य इति तेन तत्र यण् भवति, सः च यण् अग्रे वक्ष्यते इति अपि अस्माभिः तत्र दृष्टं। किञ्च तत्र प्रधिवत् रूपाणि भवन्ति। तत्रापि अमि शसि ङौ च परतः एरनेकाचो संयोग पूर्वस्य इत्यनेन सूत्रेण, एरनेकाचो संयोगपूर्वस्य इत्यनेन सूत्रेण यण् भवति। तच्च अस्माभिः अग्रे पठिष्यते। अतः सः प्रयोगः किञ्चित् अत्र स्मारितः, तेन सह अत्र तुलना उक्ता, तावदेव। समीचीनम्। ततः तत्र अस्माभिः अग्रे बहुश्रेयसी शब्दविषये विचारः आरब्धः। तत्र ययि पपि इति शब्दद्वयपठनवेलायां यापोः किद्वे च इति उणादिषु यत् सूत्रं पठितं तद् अत्र प्रयोजनवशात् स्मृतं। यद्यपि उणादिषु अस्माभिः पठिष्यते पूर्वकृदन्तप्रकरणपठनानन्तरं, ततः परं यद्यपि तत् सूत्रम् अस्माभिः पठिष्यते।
समीचीनं। ततः तत्र यणादेशः भवति, प्रधिशब्दवदेव रूपाणि भवन्ति इति तत्र कश्चन भेदः अस्माभिः ई प्रत्ययान्तस्य वातप्रमी शब्दस्य अपि च क्विप् प्रत्ययान्तस्य वातप्रमी इत्यस्य शब्दस्य च मध्ये अस्माभिः दृष्टः। समीचीनं। ततः तत्र अग्रे अस्माभिः बहुश्रेयसी इति शब्दस्य विचारः आरब्धः। तत्र बफादिभ्यश्च इति ङीष् नाम श्रेयसी शब्दस्य आदौ सिद्धिः अस्माभिः पठिता। तत्र ईयसुन् प्रत्ययः भवति, प्रशस्यस्य शः इत्यनेन श्र इति प्रत्ययः भवति। ततश्च तत्र बफी इति पदे बफादिभ्यश्च इत्यनेन ङीष् भवति इति पठितं। बहुश्रेयसी इति शब्दात् तु उगितश्च इत्यनेन सूत्रेण ङी प्रत्ययः भवति, बहुश्रेयसी इति रूपं सिद्धं भवति। तत्र मूले विग्रहः प्रदत्तः एव, नाम बहुव्रीहि समासे यः विग्रहः भवति सः मूले प्रदत्तः। बह्व्यः श्रेयस्यः यस्य सः बहुश्रेयसी इति भवति इति अस्माभिः तत्र पठितं। समीचीनं। परन्तु अस्य शब्दस्य विषये तत्र विशेषाः अस्माभिः इदानीम् अग्रे पठनीयाः वर्तन्ते। एतावान् विषयः अस्माभिः गते पाठे 170तमे पाठे पठितः। समीचीनम्। अयं तावत् इदानीं 72तमः पाठः अथवा 270तमः पाठः अथवा 270तः पाठः अथवा 72तः पाठः आरब्धः भवति। तत्र अग्रे किं कथयन्नस्ति व्याख्याता तदस्ति द्रष्टव्यम्। बहुश्रेयसी इति कथयति, स्त्रियाः पुंवदिति पुंवत्वम्, अर्थात् लौकिकविग्रहः कः? बह्व्यः श्रेयस्यः यस्य इति खलु। तर्हि अलौकिकविग्रहः कः? बह्वी जस् श्रेयसी जस् इति किल अलौकिकविग्रहः। तर्हि तत्र अलौकिकविग्रहे सति अनेकमन्यपदार्थे इत्यनेन बहुव्रीहि समासः भवति, प्रातिपदिकसंज्ञा भवति, सुब्लुक् भवति। बह्वी श्रेयसी इति अस्माकं सविधे स्थितिः लभ्यते। बह्वी श्रेयसी इति स्थितिः आलब्धा वर्तते, ततः तु भिन्ना एव स्थितिः खलु मूले वर्तते। का? बहुश्रेयसी इति। सम्यक्। अतः तत्र बहुश्रेयसी इत्यत्र बहु श्रूयते, न तु बह्वी श्रूयते। परन्तु अस्माकं सविधे समासानन्तरं सुब्लुकः च अनन्तरं बह्वी श्रेयसी इति स्थितिः लब्धा वर्तते। तर्हि तत्र किं कर्तव्यं? तत्र कथयति, स्त्रियाः पुंवदिति पुंवत्वम्। स्त्रियाः पुंवदभाषितपुंसकादनों समानाधिकरणे स्त्रियामपूर्णे प्रियादिषु इति एकं सूत्रम् अस्माभिः समासेषु तत्रापि बहुव्रीहि समासे पठिष्यते। षष्ठाध्यायस्थम् इदं सूत्रं भवति, पुंवदभावप्रकरणस्थम् इदं सूत्रं भवति। एतेन पुंवदं, परन्तु कस्य पुंवत्वम्? अर्थात् श्रेयसी इति शब्दे परतः बह्वी इति शब्दः अस्ति खलु, यत्र बह्वादिभ्यश्च इत्यनेन ङीष् इति प्रत्ययः विहितः, एवं किल। सः शब्दः बह्वी इति स्त्रीलिङ्गे यः पूर्व पदत्वेन श्रूयमाणः यः अस्ति शब्दः, सः शब्दः पुंवत्वं प्राप्नोति, अर्थात् पुंवद्भावं प्राप्नोति। अतिदेशः अयं। पुंवद्भावं यदा प्राप्नोति तर्हि पुंवद्भावे सति तत्र यः ङीप् वर्तते तस्य निवृत्तिः भवति, यश्च बह्वादिभ्यश्च इत्यनेन विहितः, एवं खलु।
तर्हि ङीप् यदि निवृत्तः तर्हि मूलशब्दः नाम यः पुल्लिङ्गे यः शब्दः भवति कः बहु स एव शब्दः तत्रापि श्रूयते। समीचीनम्। अतः तत्र बहु श्रेयसी इति रूपं लभ्यते। अस्याः पङ्क्तेः अयम् अभिप्रायः अस्ति, स्त्रियाः पुंवदिति पुंवत्वम् इत्यस्याः। समीचीनम्। ततः अग्रे कथयति गोस्त्रियोः इति ह्रस्वस्तु न ईयसः बहुव्रीहेर् क्षन्तव्यः, पुनः पठामि। गोस्त्रियोः इति ह्रस्वस्तु न, एतदनन्तरं भवन्तः अर्धविरामं किञ्चित् स्थापयन्तु। तत्र किञ्चित् अर्धविरामः अपेक्षितः पङ्क्तेः अवगमनाय। नाम प्रकृते गोस्त्रियोरुपसर्जनस्य इत्यनेन सूत्रेण बहुश्रेयसी इत्यत्र यः अन्ते ईकारः वर्तते तस्य ईकारस्य स्थाने तत्र ह्रस्वः न भवति। यथा अस्माभिः निष्कौशाम्बिः अतिखट्वः इत्यादिषु ह्रस्वः दृष्टः खलु, तद्वत् अत्रापि ह्रस्वः न भवति। ह्रस्वः नेति वाच्यं किं तत्र निषेधः वर्तते, निषेधकं वार्तिकं वर्तते किम् ईयसो बहुव्रीहेर्नेति वाच्यं नाम बहुव्रीहौ ईयसप्रत्ययान्तः यः वर्तते शब्दः तस्य गोस्त्रियोः रूपसर्जनस्य इत्यनेन सूत्रेण ह्रस्वः न भवति इत्यस्य तस्य अयमर्थः। तच्च अस्माभिः अग्रे समासेषु पठिष्यते एव। अतः श्रेयसी इत्यत्र यः ईकारः अस्ति सः ह्रस्वं न प्राप्नोति, सः तथैव ईवत् एव तिष्ठति। ततः उक्तम् इति तन्निषेधात्, नाम एवं रीत्या तस्य निषेधः उक्तः। अतः सः बहुश्रेयसी इत्यस्य ङीप् अथवा ई यः वर्तते सः दीर्घत्वेन एव तिष्ठति। अग्रे कथयति बहुश्रेयसी स इति स्थिते। तर्हि अयं शब्दः अस्ति पुंलिङ्गे, समीचीनं। परन्तु अस्य शब्दस्य अन्ते ङीप् प्रत्ययस्य ईकारः अपि अस्ति। समीचीनं। कथयति इति स्थिते प्रक्रियां दर्शयति। नाम बहुश्रेयसी स इति स्थिते प्रक्रियां दर्शयति। कथं किं दर्शयति? दीर्घज्ञन्तत्वात् इति। एवं खलु तत्र मूले पश्यन्तु, दीर्घज्ञन्तत्वात् हल्याप् इति सुलोपः। सम्यक्। नाम अस्य अन्ते दीर्घः ङीवर्णः अस्ति, तस्य तत्र गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः न विहितः वर्तते। समीचीनम्। अतः अत्र अन्ते दीर्घः अस्ति इति कृत्वा तत्र तस्य ह्रस्वत्वं क्षन्तव्य हल्याभ्यो दीर्घातसूतिस्य पृक्तं हलिति यत् सूत्रमस्माभिः पठितं तेन सूत्रेण तस्मात् परतः विद्यमानस्य सुप्रत्ययस्य लोपः भवति। बहुश्रेयसी इति सिद्धं भवति। परन्तु अवधानं कुर्वन्तु, वातप्रमी इत्यत्र तु सुप्रत्ययः यः तस्य लोपः न जातः। कुतः? यतोहि तत्र ई इति ई प्रत्ययपक्षे ईकारान्तता तस्य शब्दस्य तु उभयपक्षे अपि वर्तते। परन्तु ई प्रत्ययपक्षे सः ईकारः स्त्रीलिङ्गप्रत्ययात् लब्धः ईकारः नास्ति। ङी इत्यस्य ईकारः नास्ति। क्विपः पक्षे अपि सः धातोः ईकारः वर्तते। मीं हिंसायाम् इति खलु धातुः स्वीकृतः। अतः तस्य धातोः सः ईकारः वर्तते। समीचीनम्। ततः अग्रे प्रकृते तु बहुश्रेयसी इत्यस्मिन् शब्दे यः ईकारः वर्तते सः ञः एव वर्तते, न ङी इत्यस्य एव वर्तते। अतः हल्यादिना इत्यनेन लोपः भवति। बहुश्रेयसी यथा स्त्रीलिङ्गे गौरी, नदी, पुत्री
लेखनी, अङ्कनी, मार्जनी, भवति इत्यादयः शब्दाः खलु श्रूयन्ते। तद्वत् एव प्रकृते अपि पुल्लिङ्गे सत्यपि प्रकृते सोः लोपः भवति, बहुश्रेयसी इति श्रूयते। समीचीनम्। अन्यपदार्थः तु अत्र कश्चन पुरुषः भवति, यस्य बह्व्यः श्रेयस्यः वर्तन्ते। समीचीनम्। अग्रे कथयति, न च व्याख्यानं पश्यन्तु। ननु श्रेयसी शब्दस्य एव श्रेयसी शब्दः एव ज्ञन्तः इति। एवं खलु, श्रेयसी शब्दः यः वर्तते स एव ज्ञन्तः। न तु बहुश्रेयसी इत्यपि अत्र भवन्तः स्व अवगमनाय चिन्तयन्तु। एवं खलु, श्रेयसी शब्दः एव ज्ञन्तः वर्तते। कथयति, प्रत्ययग्रहणे यस्मात् स विहितः तदादेः एव ग्रहणात्। प्रकृते ङी प्रत्ययः कस्मात् विहितः? श्रेयस् इति शब्दात् विहितः वा, उगितश्च इत्यनेन, अथवा बहुश्रेयसशब्दात् विहितः वा इति चेत् न, प्रकृते श्रेयस् इत्यस्मात् शब्दादेव तत्र ङी प्रत्ययः विहितः वर्तते। समीचीनम्। अतः प्रकृते तत्र कथं तस्य तस्मात् परस्य सुप्रत्ययस्य लोपः क्रियते। अस्माभिः अत्र सुप्रत्ययः यः विहितः वर्तते सः तु बहुश्रेयसी इत्यस्मात् शब्दात् विहितः वर्तते, वा न वा? यतः बह्व्यः श्रेयसे इति सर्वं समासादिकं कृतं, तदनन्तरम् अन्यपदार्थे अस्माभिः सुप्रत्ययः अत्र विहितः वर्तते। स च सुप्रत्ययः श्रेयसी शब्दात् न विहितः, बहुश्रेयसी शब्दात् विहितः वर्तते। बहुश्रेयसी शब्दात् यदि विहितः वर्तते तर्हि कथं वा तस्य हल्ङ्यादिना लोपः भवितुमर्हति? यतः हल्ङ्यादिना तु तस्य एव लोपः क्रियते यः शब्दः ङन्तः भवति, ङी प्रत्ययान्तः भवति, तस्य लोपः क्रियते। अत्र तु श्रेयसी शब्दः ङन्तः, न तु बहुश्रेयसी। एवं खलु, कुतः? प्रत्ययग्रहणे यस्मात् सः विहितः तदादेरेव ग्रहणात् इत्युच्यते। प्रत्ययः कस्मात् विहितः? श्रेयस् इत्यस्मात् विहितः। अतः तदादेः एव प्रकृते ग्रहणं भवति इति। नाम श्रेयसशब्दात् विहितश्चेत् श्रेयसशब्दस्य एव अत्र ग्रहणं ङन्तत्वेन भविष्यति, बहुश्रेयस् इत्यस्य तु ङन्तत्वेन ग्रहणं न भविष्यति इत्यर्थः। समीचीनम्। ततः न च स्त्रीप्रत्यये न तदादिनियमः इति निषेधात् नेह तदादिनियमः इति वाच्यम्। एवं खलु, स्त्रीप्रत्यये न तदादिनियमः इत्यपि कश्चन नियमः वर्तते, अग्रे पठिष्यते तत्। इति निषेधात्, नाम एवं निषेधः उच्यते। न इह तदादिनियमः इति वाच्यं, नाम प्रकृते तदादिनियमः न भवति। तदादिनियमः न भवति इति कृत्वा प्रकृते श्रेयस् इति शब्दात् एव ङी प्रत्ययस्य विधानं वर्तते इति न मन्तव्यं। समग्रात् बहुश्रेयसी इत्यस्य एव ङन्तत्वं तत्र मन्तव्यम्। एवं खलु, इति तदादिनियमस्य यः निषेधः उच्यमानः वर्तते, एतेन नियमेन स्त्रीप्रत्यये न तदादिनियमः इत्यनेन तथापि न वक्तव्यम् इति। एवं खलु, तथापि न वक्तव्यं, यतोहि एषा शङ्का अथवा एष संशयः यत् तत्र श्रेयसशब्दादेव
ङी प्रत्ययः वर्तते अतः श्रेयसशब्दस्य एव ग्रहणं भविष्यति, न तु बहुश्रेयसि इत्यस्यापि ग्रहणं भविष्यति। सुलोपार्थं श्रेयसी इत्यस्य एव ग्रहणं भविष्यति, न तु बहुश्रेयसी इत्यस्य। एषा या शङ्का, तस्याः अवसरः कुतः उत्पद्यते? तदादिविधेः ग्रहणात्। तदादिविधिः तत्र केवलस्य श्रेयसशब्दस्य एव ग्रहणं कारयन्नस्ति। ञन्तत्वाय, ङी प्रत्ययान्तत्वाय तस्य निषेधः उक्तः वर्तते स्त्रीप्रत्यये न तदादिविधिः। अतः तेन प्रकृते तदादिविधिः न भवति इति अपि न वक्तव्यम्। एवं खलु? यथा आक्षेपः कृतः वर्तते खलु, यत् भवन्तः कथं वा सोः लोपम् अत्र कुर्वन्ति इति, वा न वा? कथयति अनुपसर्जने एव स्त्रीप्रत्ययैः न तदादिनियमः इति प्रतिषेधः इति। नाम अनुपसर्जने सत्येव अनुपसर्जनं नाम मुख्यम्। अनुपसर्जने एव स्त्रीप्रत्ययैः न तदादिनियमः इति प्रतिषेधः। नाम स्त्रीप्रत्ययस्य अनुपसर्जनत्वं यत्र भवति तत्र तदादिनियमः न भवति इत्युच्यते इति प्रतिषेधः इति निषेधः उच्यते। समीचीनम्। अग्रे कथ्यते इह तु उपसर्जनत्वात् तदादिनियमः अस्त्येवेति इति चेत्, नाम तत्र उच्यते इह तु उपसर्जनत्वात्, अत्र तु उपसर्जनत्वम् अस्ति। अत्र तु उपसर्जनत्वम् अस्ति, अनुपसर्जनत्वं तु नास्ति खलु। कुतः उपसर्जनत्वं वर्तते? यतः अन्यपदार्थप्रधानत्वम् अत्र वर्तते। समीचीनं। तदेव कथयति इह तु उपसर्जनत्वात् तदादिनियमः अस्त्येव, तदादिनियमः प्रवर्तते एव इति चेत्, एवं खलु। अस्तु श्रेयसी शब्दस्य एव ङन्तत्वं, श्रेयसी शब्दस्य एव ङन्तत्वं भवतु, चिन्ता नास्ति, बहुश्रेयसी इत्यस्य मास्तु, तदेव कथयति। न तु बहुश्रेयसी शब्दस्य। कथयति तथापि हल्ङ्यादिलोपोऽत्र निर्बाधः। तथापि अत्र हल्ङ्याभ्यो दीर्घात्सुति सुवृत्तमित्यनेन यः सोर्लोपः उच्यते सः अत्र निर्बाधः एव वर्तते, तत्र या कापि बाधा नास्ति। कुतः? कथयति सोः ङन्तात् श्रेयसी शब्दात् परत्वस्य अनपायात् इति। नाम प्रकृते यः सुप्रत्ययः विहितः वर्तते सः श्रेयसी शब्दात् परत्वं भजते एव खलु। अङ्गीकुर्मः बहुश्रेयसी शब्दात् नास्ति, परन्तु श्रेयसी शब्दात् तु परत्वं तस्य कथञ्चित् वर्तते एव। श्रेयसी इत्यत्र च ङी अन्ते वर्तते, अतः तस्मात् परकत्वं तु तस्य भवन्तः अपाकर्तुं न शक्नुवन्ति खलु। बहुश्रेयसी इत्यस्मात् नास्ति, अङ्गीकुर्मः, परन्तु बहुश्रेयसी इत्यस्य यः श्रेयसी इति वर्तते उत्तरपदं, तस्मात् परत्वं तु वर्तते एव किल, वा न वा? अतः तत्र कथयति अग्रे न हि हल्ङ्याभ्यः इति विहितविशेषणं प्रमाणाभावात् इति। अत्रापि किञ्चित् अवधानं कर्तव्यम्। अपि च अत्र विचारे मध्ये एकापि शृङ्खलायाः एकोऽपि भागः अवगमनपथात् च्युतः न भवतु, अन्यथा अत्रत्यः विचारः कष्टाय भवेत् अवगमने। यद्यपि सरलं सर्वं, परन्तु एकमेकं यदस्ति तस्य सम्बन्धं बुद्धौ स्थापयामः। किं कथयति न हि हल्ङ्याभ्यः इति विहितविशेषणं नाम तत्र यस्मात् ङी अपि च यस्मात् आप् इति विहितः, तस्मादेव विहितस्य सोर्लोपः स्यात्, सोर्लोपः भवतु इति हल्ङ्याभ्यः इत्यत्र नोच्यते। तत्र विहितविशेषणत्वं नास्ति। अर्थात् यस्मात् शब्दात् ङी आप् इति विहितौ तस्मादेव विहितस्य सोः लोपः भविष्यति इति तत्र नास्ति। तत्र तु
क्वापि यदि शब्दस्य अन्ते आप् वा ङीप् वा दृश्यमानं वर्तते, समीचीनं, सः तदन्तात् शब्दात् न विहितः चेदपि तत्र तस्मात् परतः सुप्रत्ययः वर्तते यदि तस्य लोपः भवति। समीचीनम्। यथा प्रकृते जानीमः श्रेयसशब्दात् ङी प्रत्ययः वर्तते। एतां पङ्क्तिम् एवं बोधयामि, अत्र उदाहरणे एव बोधयामि। ङी प्रत्ययः वर्तते। तत्र बहुव्रीहौ अस्माभिः बहुश्रेयसी इति रूपं साधितं। तर्हि तत्र हलङ्याभ्यो दीर्घात् सुतिसुकृतं हल् इति सूत्रम् एवं न कथयति यत् यस्मात् ङी विहितः यस्माच्च आप् विहितः तस्मादेव परतः विद्यमानस्य सुप्रत्ययस्य लोपः भवति। यथा प्रकृते श्रेयस् शब्दात् ङीप् विहितः, परन्तु सोर्लोपः वयं सुप्रत्ययः अस्माभिः कस्मात् विहितः, बहुश्रेयसी इत्यस्मात् विहितः। अतः तत्र बहुश्रेयसी इत्यस्मात् तत्र परतः यः प्रत्ययः वर्तते सु तस्यापि लोपः भवति। हलङ्याभ्यो इत्यस्य एतत् अयं समयः एव नास्ति, नाम एषा अपेक्षा एव नास्ति यत् यस्मात् ङी आप् विहितौ तस्मादेव सः सुप्रत्ययः विहितः स्यात्। न, बहुश्रेयसी इत्यस्मात् शब्दादपि परतः यदि सुप्रत्ययः अस्ति तस्यापि लोपः भवति। यदि श्रेयसी इत्यस्मात् परतः विद्यमानस्य एव सोः लोपः हलङ्याभ्यः इत्यनेन सूत्रेण क्रियते स्म, तर्हि तद् विहितविशेषणत्वम् इत्युच्यते। तदेव कथयनस्ति, न हि हलङ्याभ्यः इति विहितविशेषणं। कुतः? प्रमाणाभावात्। तत्र प्रमाणं नास्ति। नाम यस्मात् ङी विहितः यस्माच्च आप् विहितः तस्मादेव अपेक्षितः एषः सुप्रत्ययः। केवल श्रेयसी, नदी, गौरी इत्यादिभ्यः शब्देभ्यः विहितस्य एव सोर्लोपः भवति, परन्तु बहुश्रेयसी इत्यस्मात् विहितः सोर्लोपः न भवति। यथा प्रकृते श्रेयसी शब्दात् सुप्रत्ययः न विहितः, बहुश्रेयसी इत्यस्मात् विहितः इति हलङ्याभ्यो इति सूत्रस्य कृते नापेक्षितम्। अर्थात् तदेव तद् विहितविशेषणत्वम् इत्युच्यते। विहितविशेषणत्वं हलङ्याभ्यः इत्यस्य सूत्रस्य कृते नापेक्षितम्। नाम हलङ्याभ्यः ङाभ्यः एव विहितस्य सोर्लोपः भविष्यति न। ङन्तं यस्य पदस्य अन्ते वर्तते, यथा बहुश्रेयसी इति लब्धं वर्तते, तस्मात् विहितस्यापि सोर्लोपः भवितुम् अर्हति इति अभिप्रायः अस्याः पङ्क्तेः वर्तते। समीचीनम्। अत्र अवधानेन विहितविशेषणत्वस्य रहस्यम् अत्रैव अवगन्तव्यं, यतः अग्रे बहुत्र विहितविशेषणत्वेन चर्चाः करिष्यन्ते। समीचीनम्। तत्र उच्यते प्रमाणाभावात्, नाम तत्र यत्किमपि प्रमाणं नास्ति। सम्यक्। यद्यपि अयं विचारः मूले नोक्तः, मूले तु साक्षात् दीर्घज्ञं दत्त्वात् हलङ्याभ्यः इति सुलोपः, परन्तु यदि भवतां प्राज्ञानं किञ्चित् व्याकरणस्य वर्तते, अग्रे वा भवन्तः पठिष्यन्ति अस्मिन्नेव ग्रन्थे, तर्हि ताः शङ्काः उद्भाविताः यदा भवन्ति तदा इदं कृतम् अत्र समाधानं भवतां मार्गदर्शनं करिष्यति, अथवा शङ्कायाः समाधानं भवन्तः प्राप्स्यन्ति। यदि प्राज्ञानं तस्य प्रकरणस्य प्रकृते वर्तते तर्हि तु अधुनापि अवगमनम् अत्र भवत्येव। अन्यथा मूले तु तावदपि उक्तमेव, किं दीर्घञ्यन्तत्वात् परस्य ङेः ङी प्रत्ययस्य सुप्रत्ययस्य लोपः भवति इति। समीचीनम्। इदानीं पुनः अग्रे द्वित्राः पङ्क्तयः वर्तन्ते, तासु पुनः किञ्चित् सूक्ष्मं चिन्तनं वर्तते।
तदपि भवन्तः यथाशक्ति शृण्वन्तु, अवगमनाय यत्नं कुर्वन्तु। अवगमनं नापि भवति चेदपि चिन्तायाः विषयः नास्ति। यतः मूले सद्यः मूले यावदस्ति तावदवगतं तावदपि पर्याप्तम्। अग्रे कथयति, पश्यन्तु। कथयति सा या सा का इत्यादौ अव्याप्तेः च इति। सम्यक्। या सा का एते प्रयोगाः वर्तन्ते। यदि विहितविशेषणत्वं स्वीक्रियेत तर्हि इत्यादौ अव्याप्ते नाम इत्यादौ सोर्लोपस्य अव्याप्तिः स्यात्, दोषाय स्यात्। नाम हल्ङ्याभ्यः इति विहितविशेषणत्वं नास्ति इति द्वित्राभिः युक्तिभिः इतोपि प्रमाणयन्नस्ति ग्रन्थकारः इति विशेषः। सम्यक्। किं कथयति? या का सा इत्यादौ अव्याप्तेश्च, नाम तत्र सोर्लोपः एव न स्यात्। स्त्रीलिङ्गे इमानि रूपाणि सन्ति, टाबन्तानि। या सा का कुतः अव्याप्तिः स्यात् तदपि अवगन्तव्यं। यदि विहितविशेषणत्वं स्यात् तर्हि अग्रे कथयति तत्र सोः टाबन्तात् विहितत्वाभावात्, सुप्रत्ययः यः वर्तते सः टाबन्तात् न विहितः वर्तते। एवं खलु? तर्हि कुतः विधीयते सः? यत्तत् किमिति हलन्तेभ्यः सुबुत्पत्तौ, सा या इत्यत्र मूलशब्दः कः अस्ति? यद् दकारान्तः। सा इत्यत्र मूलशब्दः कः अस्ति? तद् दकारान्तः। का इत्यत्र मूलशब्दः कः अस्ति? किं मकारान्तः। तस्मात् तत्र सुप्रत्ययः विहितः भवति, न तु टाबन्तात् तत्र प्रत्ययः विहितः भवति। कथयति तदाद्यत्वे, नाम त्रयाणाम् अपि शब्दानां यः अन्ते वर्तते वर्णः तस्य अत्वं विधीयते। यत् इत्यत्र यः अकारः वर्तते, तद् इत्यत्र यः अकारः वर्तते, किम् इत्यत्र च यः अकारः वर्तते, पररूपं भवति। य ता किम् इत्यत्र अकारः न भवति, तत्र ब्रेकेट् मध्ये लिखन् अस्ति, पश्यन्तु, कोष्ठकयोः लिखन् अस्ति। किमः कत्वे च, किम् इत्यस्य स्थाने एव क इति आदेशः भवति। एतेषां कार्याणां कृते, नाम यत् इत्यत्र यः अन्ते दकारः वर्तते तस्य अकारादेशार्थं, तद् इत्यत्र यः अन्ते दकारः वर्तते तस्य अकारादेशार्थम्, अपि च तत्र किम् इत्यत्र च इत्यस्य स्थाने च यः क इति आदेशः अस्ति तदर्थं च परतः सुप्रत्ययः अपेक्षितः भवति। अतः टाबन्तात् अत्र सुप्रत्ययः न विधीयते। कस्मात् विधीयते? मूलशब्दात्। मूलशब्दाः के? यद् तद् किम्। समीचीनं। तदेव कथयति कत्वे च सत्येव टापः प्रवृत्तेः। ततः परमेव, नाम तस्य पररूपं भवति य त क इति सिद्धं भवति। त इत्यत्र तकारस्य तदोस्ससावनन्त्येन सकारादेशः भवति। य स क इति स्थितिः लभ्यते। ततः तत्र टाप् प्रत्ययः उत्पद्यते, सवर्णदीर्घः भवति। सम्यक्। तदनन्तरं सोः लोपः भवति, अर्थात् तत्र यः सुप्रत्ययः वर्तते सः सुप्रत्ययः टापः न विहितः, टाबन्तात् न विहितः वर्तते, हलन्तात् विहितः वर्तते। एवं किल? हलन्तात् विहितः अस्ति इति कृत्वा यदि वयं हल्ङ्याभ्यः इत्यत्र विहितविशेषणत्वं स्वीकुर्मः तर्हि तत्र किं भवति इति चेत् एका अपेक्षा भविष्यति, यदि टाबन्तादेव विहितः सुप्रत्ययः तदा एव हल्ङ्यादिना इत्यनेन लोपः भविष्यति। परन्तु या साका इत्यत्र तु टाबन्तात् सुप्रत्ययः न विहितः, तत्र तु हलन्तात् सुप्रत्ययः विहितः, अतः हल्ङ्यादिना इत्यनेन लोप एव न स्यात्।
तस्य प्रवृत्तिः एव न तत्र स्यात्, तस्य व्याप्तिः एव तत्र न स्यात्, अव्याप्तिः स्यात्, अयं च दोषः स्यात्। अतः एतेन ज्ञायते हल्याभ्यः इत्यत्र विहितविशेषणत्वं नास्ति। पुनः कथयति अग्रे, न च तत्र हलन्तात् विहितत्वेन निर्वाहः शङ्क्यः। सुप्रत्ययः हलन्तात् विहितः इति कृत्वा तस्य लोपः उच्यतां, तावन्तात् लोपः कुतः वक्तव्यः इति पुनः पूर्वपक्षः उत्तिष्ठति। एवं खलु, यथा तद् यद् तद् किम् इत्यत्र सर्वत्रापि हलन्तत्वं वर्तते खलु, तर्हि तथापि न शङ्कनीयं भवता पूर्वपक्षिणा इति उच्यमानं वर्तते। कथयति यः सः कः इत्यादौ अतिव्याप्तेः। पश्यन्तु, यः इत्यत्रापि मूलशब्दः पुल्लिङ्गे सन्ति इमानि रूपाणि, इत्यत्रापि मूलशब्दः हलन्तः यद्, सः इत्यत्र तद्, कः इत्यत्र किं, तर्हि इत्यादौ अतिव्याप्तेः, अत्रापि तर्हि हलन्तत्वम् आश्रित्य हल्यादिना सोर्लोपः स्यात्। परन्तु तथा क्रियते वा? न खलु। तथा चेत् य स क इत्यादीनि अनिष्टानि रूपाणि भवन्ति स्म। यः सः कः इति अस्ति, तत्र विसर्गलोपः अस्ति, अतः तत्र भ्रमं न प्राप्नुवन्तु, क्षन्तव्यः, विसर्गलोपः इति न वक्तव्यं, शाकल्यलोपः वर्तते, अतः तत्र भ्रमः न प्राप्तव्यः। स इत्यत्र तु एतत्ततोः सुलोपकोर्णयसमासे हलि, क इत्यत्र शाकल्यलोपः वर्तते। समीचीनम्। इत्यादौ अतिव्याप्तेः, अत्र अतिव्याप्तिः अन्यथा स्यात्। नाम अत्र अपि अनपेक्षितः सुलोपः स्यात्। अतः हलन्तत्वम् आश्रित्य तत्र सोर्लोपः याकासा यः सः कः याकासा इत्यत्र न वक्तव्यः। तत्रापि वक्तव्यश्चेत् यः कः स यः सः कः इत्यत्रापि वक्तव्यम्। एवं खलु। अग्रे कथयति कर्ता सखा इत्यादौ अव्याप्तेश्च इति। कर्तन्सु यथा सखन्सु इति साधितं खलु अस्माभिः पूर्वं, सर्वामपि प्रक्रियां भवन्तः जानन्ति। एवं कर्तृ इत्यत्रापि ऋस्थाने अनङादेशः भवति। कर्तन्सु, सखन्सु। एवं खलु। तर्हि तत्रापि यः तत्र अव्याप्तेः, तत्रापि सोर्लोपः न स्यात्। यदि विहितविशेषणत्वं स्यात् तर्हि वा न वा? तत्र कर्तृ इति ऋकारान्तात् सुप्रत्ययः विहितः भवति, सखि इति च इकारान्तात् सुप्रत्ययः विहितः भवति। अनङादेशानन्तरं तु तस्य ऋकारान्तत्वं नास्ति, तस्य इकारान्तत्वं नास्ति, सखि कर्तृसखि इत्यनयोः। अर्थात् इदानीं विहितविशेषणत्वं नास्ति। यदि विहितविशेषणत्वं स्वीकुर्मः, कुतः इदानीं तु तत्र नकारः लब्धः वर्तते। कर्तनसु, सखनसु इति, सखन्सु कर्तन्सु इति खलु पूर्वं पठितं। कर्तन इति यद्यपि अग्रे पठिष्यते, सखन्सु इति तु पठितमेव वर्तते, तद्वदत्रापि चिन्तयन्तु। अतः तत्रापि अव्याप्तिः स्यात्, नाम सोर्लोपः न स्यात् इति कृत्वा विहितविशेषणत्वम् अत्र नास्ति। अतः बहुश्रेयसी इत्यत्रापि विहितविशेषणत्वपक्षस्य मोहं त्यक्त्वा लोपः उच्यतां भोः पुल्लिङ्गे नदी गौरी इत्यादिवत् बहुश्रेयसी इत्येव बहुव्रीहौ रूपं भवति इति। अत्र ण्यन्तत्वात् सोर्लोपः वक्तव्य एव इति भावः। समीचीनम्। इति एतावान् विचारः अत्र वर्तते। यदि भवन्तः अत्र एकमेकमपि अवधानेन चिन्तनं कुर्वन्ति एकैकस्यापि, तर्हि निश्चयेनैव तत्र विषयः स्पष्टः भवति। अन्यथा गच्छता कालेन अग्रिमप्रकरणानां यदा विषयाः पठिष्यन्ते, तदा स्वयमेव इमाः जिज्ञासाः यदा उपस्थिताः भविष्यन्ति, तदा भवताम् अत्र श्रवणसंस्कारवशात् तत्र स्मरणं भविष्यति। आम्, तत्र बहुश्रेयसी शब्दसाधनवेलायाम् एतादृशः कश्चन विचारः आगतः आसीत्, अतः तत्र गत्वा सकृत् शृणुयाम् यदि, तर्हि स्पष्टता स्यात् इति। भवतु। अग्रे तत्र उच्यते
व्याख्यात्रा अग्रिमविचारं प्रति नयन्नस्ति। दीर्घाद्यसि च इति पूर्वसवर्णदीर्घनिषेधे यणि बहुश्रेयस्यौ द्विवचने किं रूपम् अत्र भविष्यति? बहुश्रेयस्यौ इति यण भवति तावदेव। ततश्च बहुवचने तदेव पूर्वसवर्णदीर्घः प्राप्तः भवति खलु, तस्य निषेधः दीर्घाद्यसि च इति अस्माभिः पूर्वं पठितः एव। दीर्घाद्यसि च इत्यनेन पूर्वसवर्णदीर्घस्य निषेधः यदि जातः तर्हि तत्र सामान्येन यण भविष्यति, बहुश्रेयस्यौ इति रूपं सिद्धं भविष्यति। बहुवचने अपि तथैव नाम पूर्वसवर्णदीर्घः न भवति, अतः यण एव सामान्यतया भवति। सस्य ऋत्वे विसर्गे सति बहुश्रेयस्यः इति रूपं सिद्धं भवति। इदानीं प्रथमा तु सिद्धा, परन्तु प्रकृते सम्बोधनविषये चिन्तनं कर्तव्यम् अस्ति। वातप्रमी इति शब्दस्य तु वातप्रमीः, हे वातप्रमीः इत्येव अस्माभिः सम्बोधनं तत्र पठितं, परन्तु अधुना तत्र अत्र विशेषः वर्तते। अत्र अपि च एकम् अवधानम् अत्र इदमपि स्थापयामः बुद्धौ। बहुश्रेयसी इति यद्यपि पुल्लिङ्गस्य रूपं, परन्तु या व्यवस्था अस्माभिः अस्य सम्बोधनविषये अधुना पठ्यमानं वर्तते बहुश्रेयसी शब्दस्य, सा व्यवस्था स्त्रीलिङ्गे विद्यमानानां नदी, गौरी, अङ्कनी, मार्जनी इत्यादीनाम् अपि सम्बोधने अस्माभिः ज्ञातव्या। सम्यक्। तत्र कथयति, हे बहुश्रेयसी स् इति स्थिते, नाम इत्यस्याम् अवस्थायां नदीकार्यं वक्ष्यन् नदीसंज्ञाम् आह। सम्यक्। नदीकार्यं कथयिष्यति अग्रे, अत्र नदीकार्यं भविष्यति, अत्र ह्रस्वः भविष्यति। वस्तुतः रूपं किं लप्स्यते अस्माकं सविधे, हे बहुश्रेयसी, यथा गौरी गौरी, नदी नदी, तद्वत् प्रकृतेपि ह्रस्वान्तम् एव रूपं वयम् अग्रे प्राप्स्यामः। परन्तु प्रकृते कथयति, नाम तत्र नदी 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 नदीकार्यं तद् नद्याश्रितं, नदीसंज्ञाश्रितं कार्यमस्ति, तत् सः ह्रस्वः। तदर्थम् आदौ नदीकार्यं वक्ष्यन् नदीसंज्ञां कथयन् अस्ति। नाम नदीसंज्ञा कस्य भवति, केन च सूत्रेण भवति, तद् आदौ अत्र उच्यमानं वर्तते। तदर्थम् अग्रे सूत्रं वर्तते। अत्र सूत्रं पठति, यूस्त्र्याख्यौ नदी इति। समीचीनं। प्रकृते यू इति एकं पदं भवति। इदं पदं प्रथमान्तं पदमेव भवति। विग्रहादिकं पश्चात् द्रक्ष्यामः, आदौ विभक्तिनिर्देशं कुर्वन्नस्मि। स्त्र्याख्यौ इदमपि प्रथमान्तं भवति, प्रथमाविभक्तेः द्विवचनान्तम् इदं रूपं भवति। नदी इत्यपि प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तम् इदं पदं भवति। विग्रहविषये व्याख्याता कथयन्नस्ति। तत्र यू इत्यस्य विग्रहं कथयन्नस्ति। किं कथयति पश्यन्तु, ईश्च ऊश्च यू इति। सम्यक्। कथयति पूर्वसवर्णदीर्घः इति। एवं खलु। नाम प्रकृते ई अपि च ऊ यः वर्तते, तत्र यू इति सिद्ध्यति खलु। यण अत्र भवति आदौ। ई ऊ, ई स्थाने यण जातः, य
उ यू अस्य यू इत्यस्य कः अर्थः? अर्थात् दीर्घ ईकारः दीर्घ ऊकारः, एवं खलु? तदनन्तरम् इतरेतरयोगद्वन्द्वः अत्र वर्तते, इतरेतरयोगद्वन्द्वसमासः। तर्हि द्विवचने अत्र प्रत्ययेन भाव्यं खलु? कः प्रत्ययः? औ। यथा राम औ रामौ, तद्वद् यु औ। यु औ इत्यवस्थायां कथयन् पूर्वसवर्णदीर्घः। नाम यु औ इत्यत्र यकारोत्तरवर्ती यः ऊकारः वर्तते, परतः च यः औ इति वर्तते, तयोः द्वयोः मध्ये पूर्वसवर्णदीर्घः भवति। पूर्वः कः? उ, दीर्घः एव अस्ति, अतः उ मध्ये न, द्वयोः स्थाने उ औ अनयोः द्वयोः स्थाने उ एव भवति, अतः द्विवचने अत्र रूपं यू इत्येव भवति इति। नाम इति प्रथमाविभक्तेः द्विवचनान्तम् इदं रूपं वर्तते इति भावः। समीचीनं। व्याख्याता अग्रे कथयति। दीर्घात् जसि च इति निषेधाभावश्छान्दसः इति। दीर्घात् जसि च पूर्वं पठितम् अस्माभिः खलु? तर्हि प्रकृते अपि सः निषेधः प्रवर्तेत। दीर्घात् जसि इचि च परतः, तर्हि यु इत्यत्र दीर्घः अस्ति एव। यकारोत्तरवर्ती ऊकारः यः यणः अनन्तरं लब्धः वर्तते, परतः इच् प्रत्याहारस्थः वर्णः औ इति अस्ति एव। तर्हि कथं वा अत्र पूर्वसवर्णदीर्घः उच्यते? दीर्घात् जसि च इत्यनेन पूर्वसवर्णदीर्घस्य निषेधद्वारा यः यकारोत्तरवर्ती ऊकारः वर्तते, तस्य यण कुतो न भवति? गौरी औ गौर्यौ, तद्वत् अत्रापि यु औ युवौ, उ स्थाने यणादेशः वकारः, युव् औ युवौ इति रूपं कुतो न भवति? एवं खलु? तर्हि तत्र उच्यते दीर्घाद्जसि चेति निषेधः भावश्छान्दसः, नाम सः निषेधः अत्र न प्रवर्तते। अत्र पूर्वसवर्णदीर्घः एव भवति। कुतः? छान्दसः। छान्दसः नाम छन्दोवत् सूत्राणि भवन्ति इति न्यायेन, एवं किल? प्रसिद्धः न्यायः अयं। सूत्राणि छन्दोवत् भवन्ति, अर्थात् वेदवत् भवन्ति। तर्हि सर्वे विधयश्छन्दसि विकल्प्यन्ते इति उच्यते, अथवा बहुलं भवति छन्दसि। अतः प्रकृते ऋषिप्रयोगसामर्थ्यात् दीर्घाद्जसि चेति निषेधः न प्रवर्तते इति भावः। कथयति अग्रे, व्याख्यानात् दीर्घयोरेव ग्रहणम् एषः अन्यः विषयः। तर्हि यदि इतरेतरयोगद्वन्द्व एव, नाम अत्र इतरेतरयोगद्वन्द्वे सति पूर्वसवर्णदीर्घः एव यदि स्वीकर्तव्यः, तर्हि ईश्च ऊश्च इति किमर्थम्? अहं वदामि, इश्च उश्च, ह्रस्वः इकारः ह्रस्वश्च उकारः एव अत्र ग्राह्यः। समीचीनं। तर्हि इ उ मेलनेन यू, अत्रापि पूर्वसवर्णदीर्घं करोमि, यू इति साधयामि अहम्, अतः दीर्घः ईकारः दीर्घः ऊकारः एव अत्र गृह्यते, सूत्रार्थे च यः दृश्यते ईदूदन्तौ इति। कुतः? तदेव कथयति, व्याख्यानात् दीर्घयोरेव ग्रहणम्। व्याख्यानं च कथं भवति? व्याख्यानं लक्ष्यं दृष्ट्वा भवति, लक्ष्यानुरोधेन इति भावः। लक्ष्यानुरोधेन प्रकृते दीर्घयोरेव ग्रहणं भवति इति। समीचीनं। ततः कथयति, स्त्रियम् आचक्षते स्त्र्याख्यौ इति। एवं खलु? स्त्र्याख्यौ इति शब्दस्य विषये अधुना कथयन् अस्ति। स्त्रियम् आचक्षते इति स्त्र्याख्यौ, एवं रीत्या तस्य व्युत्पत्तिः अत्र उच्यते। क्षन्तव्यः, आचक्षते इति नास्ति, स्त्रियम् आचक्षाते द्विवचनस्य क्रियापदं वर्तते।
आचक्षते, आचक्षाते, नैव, आचष्टे इति एकवचनम्, आचक्षाते इति द्विवचनम्, आचक्षते इति बहुवचनम्। अतः आचक्षाते नाम स्त्रीलिङ्गं कथयतः, चक्षिणः ख्यायादेशः भवति। अतः स्त्रियाख्यौ, स्त्री आख्या, स्त्री आख्या अनयोः तत्र यण भवति, स्त्रियाख्यौ इति, एवं खलु। अर्थात् स्त्रीलिङ्गं कथयतः अथवा स्त्रीलिङ्गे भवतः यौ इकारान्ताकारान्तौ शब्दौ, ईकारान्तोकारान्तौ शब्दौ, अर्थात् ईकारान्तः ऊकारान्तश्च यः शब्दः स्त्रीलिङ्गे भवति तत्र नित्यस्त्रीलिङ्गे भवति। अतः स्त्रियाख्यौ इत्यनेन तत्र नित्यस्त्रीलिङ्गता गृह्यते, तदा अग्रे वक्ष्यति आख्याग्रहणसामर्थ्यात्। समीचीनम्। अग्रे कथयति शब्दौ इति अर्थः लभ्यते, एवं खलु। नाम यु स्त्र्याख्यौ यु तौ कौ तौ शब्दौ इति अर्थद्वारा, अर्थापत्या सः अत्र अर्थः उपस्थितः भवति। सम्यक्। कथयति यु इति तद्विशेषणं, कस्य विशेषणं? स्त्र्याख्यौ, स्त्र्याख्यौ इति यत् पदं वर्तते तस्य स्त्र्याख्यौ इति पदस्य विशेषणम् इदं भवति यु इति। समीचीनम्। तदन्तविधिः अग्रे उच्यते। तदन्तविधिः एवं खलु। अतः एव तदन्तविधिना एव ईदूदन्तौ इति लभ्यते अर्थः। सम्यक्। कथयति स्त्रियाम् इत्येव सिद्धे, इदानीं सः विषयः चर्च्यते, नाम नित्यस्त्रीलिङ्गता कुतः उच्यते इति। कथयति स्त्रियाम् इत्येव सिद्धे आख्याग्रहणं नित्यस्त्रीलिङ्गलाभार्थं। किमर्थम् आख्याग्रहणं कृतवान्? यो स्त्रियां नदी एवं किमपि वक्तुं शक्नोति स्म खलु। आख्याग्रहणं कुतः? तदेव कथयन्नस्ति। स्त्रियाम् इत्येव सिद्धे आख्याग्रहणं नित्यलिङ्गलाभार्थं, नाम नित्यस्त्रीलिङ्गस्य एव तत्र ग्रहणं यथा स्यात् नदीसंज्ञा यै, अतः नित्यस्त्रीलिङ्गस्य एव शब्दस्य नदीसंज्ञा भवति, तदर्थं प्रकृते आख्याग्रहणं कृतं वर्तते इति भावः। अग्रे कथयति द्वित्वे नदी इत्येकवचनं छान्दसम्। एवं खलु। तर्हि नदी इति कुतः वचनत्वेन प्रयुज्यते? यु स्त्र्याख्यौ नद्यौ इति वक्तव्यं खलु। सर्वत्र द्विवचनमस्ति, यु इत्यत्र द्विवचनं वर्तते, स्त्र्याख्यौ इत्यत्र द्विवचनं वर्तते, तर्हि नद्यौ इत्यपि द्विवचनान्ततया एव खलु वक्तुं शक्यते, कुतो न उच्यते? एवं किल। तर्हि तत्र कथयति द्वित्वे नदी इति एकवचनं छान्दति इत्युक्तम्। अस्तु अग्रे तदाह सूत्रार्थं कथयति ईदूदन्तौ इत्यादिना मूले पश्यन्तु। ईदूदन्तौ नित्यस्त्रीलिङ्गौ नदीसंज्ञौ स्तः इति। दीर्घ ईकारान्तः यः शब्दः, दीर्घ ऊकारान्तश्च यः शब्दः, परन्तु सः नित्यस्त्रीलिङ्गे अपेक्षितः, नदीसंज्ञौ स्तः, तस्य नदीसंज्ञा भवति। नदी इति एकवचनस्य छान्दसत्वात् साधुत्वं मन्तव्यम्। समीचीनम्। अतः हे बहुश्रेयसी सु इत्यस्य स अवशिष्यते इत्यवस्थायां बहुश्रेयसी इति शब्दः नदीसंज्ञकः भवति, परन्तु शङ्का भवतां बुद्धौ अस्मिन् समये एव जाता अस्ति, अहं जानामि, अथवा अवगन्तुं शक्नोमि मनस्थितिं। बहुश्रेयसी शब्दस्तु पुल्लिङ्गे साध्यमानः अस्ति। भोः, कथमस्य नित्यस्त्रीलिङ्गत्वं भवता स्वीक्रियमाणं वर्तते? ततः अम्बारसनद्योः ह्रस्व इति अग्रे सूत्रेण यस्य कृते नदीसंज्ञकः शब्दः अपि अपेक्षितः भवति, तेन ह्रस्वः अत्र उच्यमानः वर्तते। ततः एङ् ह्रस्वासम्बुद्धेन तस्य लोपे सति एङ् बहुश्रेयसि इति रूपं कथं साध्यमानं वर्तते? इदं तु अन्यपदार्थप्रधानत्वात् स्त्रीलिङ्गे वर्तते खलु इति चेत्
तस्याः अपि जिज्ञासायाः समाधानं नूनमेव अचिरेण भविष्यति। सद्यः ततः पूर्वं व्याख्याता किं कथयन्नस्ति तत् पश्यामः। कथयति यो किं मात्रे नाम यु इति किमर्थम् उक्तं नाम दीर्घ ईकारान्तः दीर्घ ऊकारान्तः इत्येव कुतः उच्यते इति चेत् तत्र नैव सूत्रं यदि एतावदेव उच्येत किं स्त्र्याख्यौ नदी इत्येतावदेव यदि सूत्रम् उच्येत तर्हि तत्र का हानिः कः दोषः इति चेत् कथयति मात्रे इति तत्र मातृ इत्यस्य शब्दस्य ऋकारान्तस्यापि क्षन्तव्यं नदीसंज्ञा स्यात्। तर्हि चतुर्थीविभक्तेः एकवचनमस्ति मातृ ए अस्याम् अवस्थायां मातृशब्दस्य इदानीं नदीसंज्ञा अस्ति यदि सूत्रे यु नास्ति तर्हि किं स्यात् अग्रे कथयन्नस्ति आणनद्याः इति न भवति। नदीसंज्ञकात् परतः ङितः आडागमः स्यात् इति तस्य अर्थः। पूर्वमपि इदं सूत्रं स्मृतं सद्यः पुनः प्रत्युदाहरणे तस्य चर्चा जाता वर्तते। ग्रन्थक्रमानुसारं तु अग्रे तत्सूत्रं पठिष्यते। समीचीनम्। अतः तत्र आणनद्याः इत्यत्र एतेन तत्र आडागमे सति मातृ आ ए आटश्चैत्यनेन वृद्धिः स्यात् तदपि सूत्रम् अग्रे अचिरेण पठिष्यते। मातृ ऐ तदनन्तरं यण स्यात् मात्रै इति अनिष्टं रूपं स्यात् यदि यु इति नोच्येत यदि स्त्र्याख्यौ नदी इत्येव यदि उच्येत। सम्यक्। अतः यस्य कस्यापि शब्दस्य स्त्रीलिङ्गे विद्यमानस्य तत्र नदीसंज्ञा न स्यात् इत्येतदर्थं यु इत्यस्य पदस्य ग्रहणं सूत्रे कृतम् इति भावः। सम्यक्। अग्रे कथयति स्त्रीलिङ्गौ इति किम् ततः स्त्रीलिङ्गौ इति कुतः नाम स्त्र्याख्यौ इत्यतः यः अर्थः लब्धः वर्तते स्त्रीलिङ्गौ इति कुतः उक्तं तद्विषये कथयति वातप्रम्ये एवं खलु इदमपि चतुर्थीविभक्तेः एकवचने वर्तते। वातप्रमी शब्दः पठितः अस्माभिः सः पुल्लिङ्गस्थः न तु स्त्रीलिङ्गस्थः। स्त्रीलिङ्गे सः शब्दः नास्ति। समीचीनं। ततः चेत् प्रकृते अपि स्त्रीलिङ्गे यः नास्ति परन्तु ईकारान्तः वर्तते ततः परतः विद्यमानस्य ङे इत्यस्य आडागमः स्यात्। वातप्रमी आ ए अनयोः वृद्धिः स्यात्। वातप्रमी ऐ तदनन्तरं यण स्यात्। वातप्रम्य ऐ वातप्रम्यै इति अनिष्टं रूपं स्यात्। परन्तु रूपं तु किमस्ति वातप्रम्ये इत्येव तत्र रूपं वर्तते। समीचीनम्। इति अस्मिन् प्रत्युदाहरणे विशेषः भवति। अग्रेपि अत्र एकं प्रत्युदाहरणम् उच्यमानं वर्तते। तस्य विचारणां वयम् अग्रिमे पाठे करिष्यामः। यतोहि तस्मिन् विषये किञ्चित् बोधनीयम् अपि भवति प्रत्युदाहरणस्य स्वरूपमपि वक्तव्यं भवति। तत्र कालः अपेक्षितः। तदनन्तरं वयम् अग्रिमेषु विषयेषु अत्र प्रवेक्ष्यामः। अद्यतनः तु अयं पाठः अत्रैव अस्माभिः उपसंह्रियते। एवञ्च तत्र बहुशेषि शब्दविषये एव अस्माभिः चिन्तनं क्रियमाणं वर्तते। केचन प्रौढाः अपि विचाराः मध्ये श्रुताः तान् बुद्धौ स्थापयामः। मङ्गलं मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र 270तमः पाठः सम्पन्नतां गतः।